अस्माभिः शीघ्रं दृष्टं सन्देहः अस्ति तर्हि भवन्तः प्रष्टुं शक्नुवन्ति, नो चेत् वयम् अग्रे गच्छामः। वस्तुतः अहम् एतत् समापयितुमेव इच्छामि, अद्य वा अग्रिमकक्षायां वा इदं समापयिष्यामः प्रकरणं। ततः परं पश्यामः। इदानीं तदनन्तरं तालव्यषकारान्तप्रातिपदिकानि आरभ्यन्ते। तत्र प्रथमं प्रातिपदिकं तावत् तादृश् इति प्रातिपदिकं। तादृश् इति प्रातिपदिकं कथं लभ्यते इत्येतद्विषये अत्र किञ्चित् उच्यते। यदादिषु दृशः अनालोचने कञ्च। यदादिषु इदं सप्तम्यन्तम् अस्ति, अतः नाम अस्मिन् अष्टाध्यायीग्रन्थे तत्रोपपदं सप्तमीस्थम् इति एकं सूत्रमस्ति। नाम यत्र सप्तम्यन्ते भवति पदं तत् उपपदम् इति संज्ञां लभते। तत्र उपपदं सप्तमीस्थं नाम सप्तम्यन्तेन विद्यमानम् उपपदम् इति संज्ञां लभते इति। इदानीं त्यदादिषु इति सप्तम्यन्तम् अस्ति, अतः उपपदम् इति अस्य संज्ञा लभ्यते। तेन त्यदादिषु उपपदसंज्ञकेषु त्यदादिषु उपपदेषु इति लभ्यते। नाम त्यदादयः यत्र उपपदानि भवन्ति तदा दृशधातोः कञ् इति प्रत्ययः भवति। कञ् इति प्रत्ययः भवति। च इत्युक्तं चकारेण क्विन् अपि समुच्यते। तेन त्यदादिषु उपपदेषु दृशधातोः कञ् प्रत्ययः भवति, क्विन् प्रत्ययोऽपि भवति इति लभ्यते। तदा इत्युक्ते अनालोचने। आलोचनम् इत्युक्ते ज्ञानम् इत्यर्थः, अनालोचनम् इत्युक्ते अज्ञानम् इत्यर्थः। नाम यदा दृशधातोः अर्थः ज्ञानार्थकः न भवति, अज्ञानार्थकः भवति, तदा दृशधातोः कन् प्रत्ययो भवति, चकारात् क्विन् अपि भवति। इदानीं कन् प्रत्यये सति तादृक्षः इति रूपं भवति, अदन्तं प्रातिपदिकं भवति, तस्य च प्रक्रिया रामशब्दवत् भवति। अतः इदानीं तस्य नाम तस्य अपेक्षा नास्ति। इदानीं वयं हलन्तेषु स्मः इति कृत्वा क्विन् प्रत्यये सति किं रूपं भवति इति अत्र विचारः क्रियते। नाम तद् इत्युक्तं दृशधातुः क्विन् प्रत्ययः, तद् दृश्यु क्विन् इत्यस्ति। इदानीं पुनः सर्वरूपित्वात् तद् दृश्य इति लभ्यते। इदानीम् अत्र अन्य सूत्रम् उच्यते सर्वनाम्नः। नाम सर्वनाम्नः स्थाने आ इत्यादेशो भवति। सर्वनाम्नः इति षष्ट्यन्तं कदा इत्युक्ते दृग्दृशवतुषु इति पूर्वसूत्रात् अनुवर्तते। तेन दृशवतुषु पदेषु दृग्दृशवतुषु इत्येतेषु पदेषु सर्वनाम्नः प्रातिपदिकस्य सर्वनाम्नः शब्दस्वरूपस्य आकारः आदेशो भवति। अलन्त्यस्य इति परिभाषया अन्त्यस्य दकारस्य स्थाने आकारः भवति। तेन ता दृश् इति वर्तते। इदानीम् अकसवर्णदीर्घः सूत्रेण सवर्णदीर्घे सति तादृश् इति इदं कृदन्तं प्रातिपदिकं लब्धम्। अस्मात् प्रथमेकवचनविवक्षायां स्वीकृत्य तादृशसु इत्यस्ति। हल्ङ्याभ्यो दीर्घस्य इत्यस्य पृक्तं हल् इति सूत्रेण सुलोपः तादृश् इत्यस्ति। इदानीं वश्च भ्रश्च मृजे जराज भ्राज छशांशः इति पूर्वं सूत्रम् आगतं। नाम शान्तधातुः यः भवति तस्य अन्त्यस्य शकारस्य स्थाने शकारो भवति, मूर्धन्यो भवति इति तस्य अर्थः। इदानीं तादृश् इति तालव्यान्तः अयं धातुरस्ति इति कृत्वा तत्र तालव्यस्य शकारस्य स्थाने मूर्धन्ये शकारे कृते तादृश् इति वर्तते। इदानीं झलाञ्जशोन्ते इति सूत्रेण शकारस्य स्थाने कृते तादृड् इति जाते। इदानीं वावसान क्विन् प्रत्ययस्य कुः तादृड् इति जाते। क्विन् प्रत्ययस्य कुः इति सूत्रेण कुत्वे डकारस्य स्थाने गकारे कृते वावसाने इति सूत्रेण चत्वविकल्पे तादृक् इति रूपद्वयं सिद्ध्यति। अत्र बहूनि सूत्राणि अपेक्षन्ते। यदि एकं रूपं ज्ञायते तर्हि अन्यानि सर्वाण्यपि ज्ञायन्ते, तत्र चिन्ता नास्ति। अत्र एकवारम् अर्थं पश्यामः।
यदादिषु दृशु अनालोचनेकञ्च यदादिषु उपपदेषु अज्ञानार्थात् दृशेः कन्यु चात् क्विन्। इदानीम् आ सर्वनाम्नः आकारः अन्तादेशस्य दृग् दृश्वतुषु तादृक् तादृक् इति रूपद्वयम् अवगतं। तर्हि एकवारं वदन्ति चेत् वयम् अग्रे गच्छामः, नो चेत् नापेक्षितं तर्हि वयम् अग्रे गच्छामः। एकवारं उच्यते चेत् पर्याप्तं। वलं रामकृष्णमहोदय भवन्तः वदन्ति वा? तादृक् महोदय, तादृक् इति स्थिते तादृक्सु इति स्थिते उपदेशे जिन्मासिके इति सूत्रेण उकारस्य इत्संज्ञायां प्रातिपदिकं कृदन्तप्रातिपदिकं तादृश किल? एवं एवं तादृश इत्येव तादृक् इति उक्तवान्। तादृश सु इति स्थिते उपदेशे जिन्मासिके इति सूत्रेण उकारस्य इत्संज्ञाया तस्य लोपः इति सूत्रेण तस्य लोपे तादृश स इति जाते हल्ङ्याभ्यो दीर्घात् सुतिस्य पृक्तं हल् इति सूत्रेण सुलोपे तादृश इति जाते व्रश्च भ्रश्च सृज मृज यज इत्यादि सूत्रेण शकारस्य शकारादेशे तादृश इति जाते झलां झषोन्ते इति सूत्रेण झलां झषोन्ते इति सूत्रेण शकारस्य डत्वे वा महोदय? नत्वे न झलां डत्वे डकारादेशे डकारः डकारः आम् जलां झषोन्ते इति सूत्रेण शकारस्य डत्वे तादृड् इति जाते क्विन् प्रत्ययस्य कुहु इति सूत्रेण डकारस्य स्थाने गकारादेशे तादृग् इति जाते वावसाने इति सूत्रेण वैकल्पिकत्वेन गकारस्य चर्त्वे तादृक् इति रूपं सिद्ध्यति। वावसाने इति सूत्रेण वैकल्पिकत्वेन तदभावपक्षे तादृग् इत्यपि रूपं सिद्ध्यति। एवम् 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 अन्यत्र अजादिषु प्रत्ययेषु परेषु केवलं प्रत्ययमेलनम् अन्यत् नास्ति। तादृश औ तादृशो तादृश अस्तु तादृश तादृशः एवम् अजादिषु प्रत्ययेषु सर्वत्रापि प्रत्ययमेलनं हलादिषु प्रत्ययेषु परेषु अत्र उक्तानि सर्वाणि कार्याणि नाम एवं षत्वं जस्त्वं कुत्वं एतत् सर्वं प्रथमेकवचने यथा उक्तं तद्वत् हलादिषु प्रत्ययेषु सर्वं भवति। तादृग्भ्यां तादृग्भिः रूपाणि भवन्ति। तदनन्तरं विच् इति प्रातिपदिकं विश् इति अत्रापि समाना प्रक्रिया विश् इति प्रातिपदिकात् प्रथमेकवचने विश् सुलोपः विश् इति वर्तते। अयमपि शकारान्तः अस्ति इति कृत्वा अत्रापि व्रश्च भ्रश्च इत्यादि सूत्रेण षत्वं विश् इति वर्तते। पुनः झलाञ्जशोन्ते इति सूत्रेण शकारस्य स्थाने डकारः पुनः वावसाने इति सूत्रेण चत्वविकल्पः बिट् बिड् इति रूपद्वयं सिद्ध्यति। बिट् बिड् अत्र क्विन् प्रत्ययस्य कुः इति नास्ति यतः अत्र क्विन् प्रत्ययः नागतः अत्र क्विन् प्रत्ययः नागतः इति कृत्वा कृतं नास्ति। केवलं षत्वं जस्त्वचत्वे भवतः विट् विड् विषौ विषः अजादिषु प्रत्ययेषु सर्वत्रापि प्रत्ययमेलनं येषु परेषु पुनः षत्व जस्त्वचत्वे नाम जस्त्वचत्वानि भवन्ति। विद्भ्यां विद्भिः इत्येवं रूपाणि भवन्ति। तदनन्तरं नश् इति प्रातिपदिकम् उच्यते। महोदय तत्र सप्तमी बहुवचने अपि द्वे रूपद्वयम् अस्ति इति चिन्तयामि। वित्सु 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 इति तत् सूत्रमस्ति खलु। डस्सि धुट् इत्यनेन धुडागमः भवति।
धुडागमस्य वैकल्पिकत्वेन विक्सु वित्सु इति रूपद्वयं भवति। आं महोदय। सन्धिषु टस्सि धुट् इति सूत्रम् आगतं खलु, तदत्रापि प्रवर्तते। अतः सप्तमी बहुवचने एवं। तदनन्तरं नश् धातुः नाम नश् इति सकारान्तं प्रातिपदिकं सति विलोपे नश् इति वर्तते। इदानीम् अत्र किञ्चित् क्लेशः अस्ति, न सम्यक् न श्रूयते, कदाचित् सम्यक् श्रूयते, कदाचित्। इदानीं श्रूयते वा? हा, इदानीं श्रूयते। इदानीं सम्यक् श्रूयते। एवं। इदानीमपि किञ्चित् निर्निमेषं न श्रूयते। एकं सेकण्ड्, द्वारं उद्घाटयामि। आम्, इदानीं श्रूयते वा? आम्, इदानीं श्रूयते महोदय, धन्यवादः। एवं। तदनन्तरं शकारान्तप्रातिपदिकम् अन्यद् उच्यते नश् इति प्रातिपदिकं। नश् इत्यस्मात् सुप्रत्यये सुलोपे नश् इत्येव वर्तते। इदानीं अत्र सूत्रमुच्यते नाम अत्रापि वस्तुतः नश् इत्यपि शकारान्तम् अस्ति इति कृत्वा अत्रापि भ्रश्च भ्रश्च मृजेति सूत्रेण शत्वं, शत्वानन्तरं जस्त्वं, जस्त्वानन्तरम् अत्र सूत्रमुच्यते नशेर्वा इति सूत्रम्। नशेः वा अत्र कुः इत्यनुवर्तते, किं प्रत्ययश्च कुः इत्यस्मात्, तेन नशेः कुः भवति विकल्पेन इति लभ्यते। नाम नशेः अन्त्यस्य स्थाने कुः विकल्पेन भवति इति। अत्र को संयोगाद्यन्ते च इत्यस्मात् अन्ते च इत्यनुवर्तते, पदस्य क्रियते, तेन पदान्ते इति लभ्यते। एवमेव नाम झलि इत्यपि अनुवर्तते, तेन झलि पदान्ते च इति लभ्यते। तेन नशेः कवर्गः अन्तादेशः वा भवति पदान्ते इति लब्धम्। अत्र प्रकृते नाट् इति पदान्तमस्ति इति कृत्वा डकारस्य स्थाने वैकल्पिकत्वेन कवर्गादेशे नग् इति जाते वावसाने इति सूत्रेण चत्वविकल्पे नक् नग् इति रूपद्वयं भवति। नशेर्वा इति सूत्रस्य वैकल्पिकत्वेन तदभावपक्षे नड् इति जाते वावसाने इति सूत्रेण चत्वविकल्पे नट् नड् इति रूपद्वयं सिद्ध्यति। एवञ्च अत्र प्रथमेकवचने एव चत्वारि रूपाणि सन्ति। नक् नग् नट् नड्। जस्त्वानन्तरं कुत्वे सति रूपद्वयं, कुत्वा अभावेपि रूपद्वयम्, एवञ्च रूपचतुष्टयं भवति। नक् नग् नट् नट् इति। तदनन्तरम् अजादिषु प्रत्ययेषु पदेषु केवलं प्रकृतिप्रत्ययमेलनं, विशेषः नास्ति। नशौ नशः नशं नशौ। यदा नट् इति प्रथमेकवचनरूपं यद् भवति तद् नटराजः इति यदि वयं वदामः तदपि तत्सम्बन्धी पदमेव वा? न स्यात्, यतः नटराज इत्यत्र नट धातुः, अत्र नश् धातोः अर्थः नश अदर्शने इति धातुः। नश अदर्शनार्थकः यद् धातुः, अतः नाम आदर्शनकर्ता इत्येव अत्र लभ्यते। पुनः तत्रापि अस्माकं संस्कृते अस्माकं बुद्धिमाश्रित्य कस्यापि पदस्य कमपि अर्थं वयं वक्तुं प्रभवामः। अत्र उपपादनक्षमता अस्माकं प्रतिभा भवेत् तावदेव। अतः नट् इत्यनेन शिवः वक्तुं न शक्यते वा इत्युक्ते पुनः वयं किञ्चित् व्युत्पाद्य शिवमपि आनेतुं शक्नुमः, परन्तु साक्षात् शब्दतः सः अर्थः नायाति। किञ्चित् धातु तु किञ्चित् पृथक् अस्ति किल, यदा भवतः उक्तं नट इति अन्यधातु, तत्र अन्यधातुना तत् प्रातिपदिकं कृदन्तं प्राप्तम्। एवम् एवम् एवम्। अनन्तरं आजादिषु प्रत्ययेषु केवलं प्रयुक्तप्रत्यये संयोगः, हलादिषु प्रत्ययेषु पुनः तत्र विकल्पः। नग्भ्यां नग्भ्यां नग्भिः नग्भिः एवमिति रूपद्वयं तत्र भवति। सप्तमी बहुवचने पुनः रूपत्रयं भवति। नक्सु नक्सु इत्येकं रूपं, नक्षु इति अपरं रूपं, रूपत्रयं भवति सप्तमी बहुवचने।
तदनन्तरं स्पृशधातुः स्पृश् इति पुनः नाम घृतस्पृश् इत्यादिकं प्रातिपदिकम् इदमपि तालव्यशकारान्तं विशेषप्रातिपदिकम् अस्य प्रक्रिया कथं भवति इति अत्र उच्यते घृतस्पृश् नाम घृतं स्पृशति इत्यर्थे घृतस्पृश् इति प्रातिपदिकं लब्धम् इदानीं घृतस्पृश् इत्यस्मात् सुप्रत्यये आल्न्यादिसूत्रेण सुलोपे घृतस्पृश् इति वर्तते अत्र पुनः भ्रश्च भ्रश्चेति सूत्रेण नाम षत्वं शकारानन्तरं पुनः जस्त्वं जस्त्वानन्तरम् अत्र क्विन् प्रत्ययः वर्तते अनेन अत्र वक्ष्यमाणेन सूत्रेण क्विन् प्रत्ययः उच्यते घृसं स्पृशति इत्यर्थे अत्र स्पृशः अनुदके क्विन् इति सूत्रमस्ति स्पृशः अनुदके क्विन् नाम अनुदके उपपदे नाम उदकभिन्ने उपपदे उदकम् इति पदं यदा उपपदं न भवति तदा स्पृशः स्पृशधातोः क्विन् प्रत्ययः भवति इत्यस्य अर्थः इदानीं घृतं स्पृशति इत्यत्र उदकम् इति नास्ति इति कृत्वा घृत इत्युपपदपूर्वकात् स्पृशधातुः क्विन् प्रत्यये सति घृतस्पृश् इति प्रातिपदिकं लब्धम् इदानीम् अस्य सुलोपादिषु कार्येषु कृतेषु घृतस्पृड् इत्यवस्थायाम् इदानीम् अत्र क्विन् प्रत्ययः कृत इति कृत्वा क्विन् प्रत्ययस्य कुः इति सूत्रेण कवर्गादेशे घृतस्पृक् घृत पुनः चत्वविकल्पे घृतस्पृक् घृतस्पृक् इति रूपद्वयं सिद्ध्यति पुनः अजादिषु प्रत्ययेषु परेषु केवलं प्रकृतिप्रत्ययमेलनं घृतस्पृशौ घृतस्पृशः एवं रूपाणि पुनः हलादिषु प्रत्ययेषु परेषु घृतस्पृग्भ्यां घृतस्पृग्भिः घृतस्पृशे घृतस्पृग्भ्यां घृतस्पृग्भ्यः इत्येवं रूपाणि भवन्ति अत्र विशेषः एतदेव क्विन् प्रत्ययः भवति तर्हि क्विन् प्रत्ययस्य कुः इति सूत्रेण कुत्वं भवति तदभावस्य कुत्वं नास्ति अन्यत् सर्वं सर्वत्रापि समानम् महोदय एवं तदनन्तरं पुनः चकारान्त प्रातिपदिकम् अत्र आरभ्यते मूर्धन्यान्त प्रातिपदिकं दधृष् इति प्रातिपदिकं दधृष् इत्यस्य ऋत्विक् दधृक् स्रग् दिगुष्णि इञ्चु यजि क्विञ्चाञ्च इति सूत्रेण क्विन् प्रत्ययः निपात्यते तेन दधृष् इत्यस्मात् क्विनि दधृष् इत्यत्र शकारस्य जस्त्वेन डकारे कृते पुनः क्विन् प्रत्ययस्य कुः इति सूत्रेण डकारस्य स्थाने चत्वे दधृक् इति जाते पुनः वावसाने इति सूत्रेण चत्वविकल्पे दधृक् दधृक् इति रूपद्वयं सिद्ध्यति पुनः अत्रापि अजादिषु प्रत्ययेषु केवलं प्रकृतिप्रत्ययसंयोगः हलादिषु प्रत्ययेषु पुनः षत्वं जस्त्वं क्विन् प्रत्ययस्य कुः इति कुत्वम् इमानि भवन्ति तेन ददृग्भ्याम् इति ददृग्भिः ददृशे ददृग्भ्यां ददृग्भ्यः इत्येवं रूपाणि भवन्ति तदनन्तरं पुनः शकारान्त प्रातिपदिकं शकारान्त विशेष प्रातिपदिकम् अत्र उच्यते रत्नमुष् इति प्रातिपदिकं नाम रत्नानि नाम मुष्णाति इत्यर्थे रत्नमुष् इति प्रातिपदिकम् अस्ति इदानीं मुष्णाति नाम किं महोदय मुष्णाति नाम चोरयति इत्यर्थः ओ अस्तु इदानीं रत्नमुष् इत्यस्मात् सुप्रत्यये सुलोपे रत्नमुष् इत्यत्र पुनः जलाञ्जशोन्ते इति सूत्रेण शकारस्य स्थाने डकारे रत्नमुड् इति जाते पुनः वावसाने इति सूत्रेण चक्विकल्पे रत्नमुड् इति रूपद्वयं सिद्ध्यति अत्रापि अजादिषु प्रत्ययेषु केवलं प्रकृतिप्रत्ययसंयोगः हलादिषु पुनः जस्त्वं रत्नमुड्भ्यां रत्नमुद्भिः रत्नमुषे रत्नमुद्भ्यां रत्नमुद्भ्यः इत्येवं रूपाणि महोदय अत्र क्विन् प्रत्ययः न निपात्यते किल खलु एव कुत्वमपि नास्ति जलां जषोन्ते यस्य अनन्तरं एवं कुत्वमेव नास्ति जस्त्वानन्तरं च भावसाने इत्यनेन चत्वविकल्पः तावदेव आं महोदय तदनन्तरम् अत्र पुनः शकारान्त विशेषप्रातिपदिकम् उच्यते षष् इति प्रातिपदिकम् इदं नित्यबहुवचनान्त प्रातिपदिकम् यथा द्विशब्दः नित्यं द्विवचनान्तः त्रिशब्दः नित्यं बहुवचनान्तः चतुश्शब्दः नित्यं बहुवचनान्तः पञ्चमशब्दः नित्यं बहुवचनान्तः इत्येवं प्रतिपादितं
एवं षष्शब्दोऽपि नित्यं बहुवचनान्तः अतः अस्मात् बहुवचनप्रत्ययाः एव भवन्ति। इदानीं षष् इत्यस्मात् प्रातिपदिकात् जस् प्रत्यये षष्षु जस् इति जाते अनुबन्धरूपे षष्षु अस् इति जाते। इदानीम् अस्य षट् संज्ञा अस्ति। श्नान्ता षट् षकारान्त संख्यावाचकानाम् एवं नकारान्त संख्यावाचकानां च षट् इति संज्ञा भवति इति उच्यते। इत्युक्तम् इतः पूर्वम् आगतम्। श्नान्ता षट् श्नान्ता अत्र बहुगणवतु दत्संख्या इत्यस्मात् संख्या इत्यनुवर्तते। तेन श्नान्ता संख्या नाम षकारान्ता संख्या अथवा नकारान्ता संख्या षट् इति संज्ञां लभते इति लब्धम्। इदानीं षष् इति प्रातिपदिकं षकारान्तमस्ति एवं संख्यावाचकं च अस्ति इति कृत्वा अस्य षट् संज्ञाया कृताय किं भवति इत्युक्ते षड्भ्यो लुक् इत्यनेन षट्संज्ञकात् प्रातिपदिकात् परस्य जसः अथवा शसः लुक् भवति इत्युक्तत्वात् लुकि सति षष् इति जाते। इदानीं पुनः झलाञ्जशोन्ते इति सूत्रेण षकारस्य स्थाने डकारे वावसाने इति सूत्रेण चत्वविकल्पे षड् षड् इति रूपद्वयं सिद्ध्यति। एवम् अत्र द्विवचने द्वितीया बहुवचनेपि इयमेव प्रक्रिया। षष्षु षस् षष्षु अस् पुनः षष् इत्यस्य श्नान्ता षट् इति सूत्रेण षट्संज्ञा षट्संज्ञायाः सत्त्वात् षड्भ्यो लुक् इति सूत्रेण शसः लुक् षष् इति लब्धम्। इदानीं झलाञ्जशोन्ते इति सूत्रेण षकारस्य स्थाने डकारः वावसाने इति सूत्रेण चत्वविकल्पः षट् षड् इति रूपद्वयं सिद्ध्यति। तदनन्तरं हलादिषु प्रत्ययेषु पदत्वमस्ति इति कृत्वा षकारस्य झलाञ्जशोन्ते इति सूत्रेण जस्त्वं षड्भिः षड्भ्यः षड्भ्यः षण्णाम् इति रूपाणि भवन्ति। सप्तमी बहुवचने षष्षु जस्त्वं षट्सु अत्रापि एवम् अत्र षण्णाम् इति प्रक्रियायां कश्चित् विशेषः इत्युक्ते प्रधाना प्रक्रिया। इयं प्रक्रिया वस्तुतः तत्र सन्धिषु अस्माभिः दृष्टा। पुनः एकवारं तत् पश्यामः। षष् आम् इत्यवस्थायां षष्ठी बहुवचने षष् आम् इत्यवस्थायाम् इदानीं षट् चतुर्भ्यश्च इति पूर्वं सूत्रम् आगतं। षट् चतुर्भ्यश्च नाम षष् इत्यस्मात् एवं चतुरश्च चतुर् इत्यस्मात् च परस्य आमः नुट् इत्यागमः भवति इत्युक्तं पूर्वम्। इदानीं षष् इति प्रातिपदिकम् अत्र अस्ति इति कृत्वा अस्मात् परस्य आमः नुडागमे षष्षु न आम् इति लब्धम्। इदानीं झलाञ्जशोन्ते इति सूत्रेण षकारस्य स्थाने डकारः षड् नाम् इति लब्धम्। इदानीं डकार नाम तवर्गयोः यः अस्ति इति कृत्वा ष्टुना ष्टुः इति सूत्रेण नकारस्य स्थाने नकारः षड् नाम् इति लब्धम्। इदानीं प्रत्यये भाषायां नित्यम् इति वार्तिकेन डकारस्य स्थाने अनुनासिके नकारे षण्णाम् इति रूपं सिद्ध्यति। अत्र इयं प्रक्रिया एकवारम् उच्यते तर्हि सम्यक् भवति इति भाति। एकवारं कृष्णमहेश महोदय भवन्तः वदन्ति वा? शस् आम् इति स्थिते षट् चतुर्भ्यश्च इति सूत्रेण नुमागमे कृते षष् नाम् इति स्थिते जलाञ्जशोन्ते इति सूत्रेण षड् नाम् इति स्थिते ष्टुना ष्टुः इति सूत्रेण षड् नाम् इति स्थिते प्रत्यये भाषायां नित्यम् इति वार्तिकेन डकारस्य नकारे कृते षण् नाम् इति जाते संहितोच्चारणे षण्णाम् इति वर्तते। षण्णाम् इति रूपं सिद्ध्यति तावदेव। एवं तदनन्तरं सप्तमी बहुवचने अत्रापि रूपद्वयं जस्त्वानन्तरम् इदं डकारान्तं प्रातिपदिकं पदमपि अस्ति इति कृत्वा अत्रापि डस्सि धुट् इति सूत्रेण धुडागमस्य विकल्पेन प्रवृत्तिः भवति। यदा धुडागमः प्रवर्तते
तदा षट्सु इति रूपं धुडागमस्य वैकल्पिकत्वेन तदभावपक्षे षट्सु इत्यपि रूपद्वयम् इतः पूर्वं यथा उक्तं तद्वत् तदनन्तरम् अत्र पिपठीष् इति पुनः षकारान्त विशेष प्रातिपदिकम् अप्रोच्यते पिपठीष् इति प्रातिपदिकं नाम पठितुमिच्छति पठितुम् इच्छा इत्यर्थे पिपठिषा इति वर्तते पिपठिष इत्यस्मात् सन्नन्तात् धातोः निष्पन्नमिदं प्रातिपदिकं पिपठिष् इति प्रातिपदिकं विप्रत्यये अकारलोपे सति पिपठिष् इति लभ्यते पिपठिष् इति इदानीम् एवं पिपठिष् इत्यस्मात् अत्र सुबुत्पत्तिः भवति पिपठिष् सु इत्यवस्थायाम् अत्र हल्न्याभ्यो दीर्घसूत्रस्य पृक्तं हलितसूत्रेण सुलोपः पिपठिष् इति वर्तते इदानीम् अत्र पिपठिष् इत्यत्र वस्तुतः पठितुमिच्छा इत्यर्थे सन् प्रत्ययः वर्तते तत्र सन् प्रत्यये विद्यमानस्य अवयवस्य सकारस्य स्थाने षत्वं क्रियते आदेशप्रत्यययोः इति सूत्रेण षत्वं क्रियते इदानीम् आदेशप्रत्यययोः इति सूत्रेण कृत षत्वदृष्ट्या इदं ऋत्वम् असिद्धं भवति किमर्थमित्युक्ते स सजुषोरुः इति सूत्रं कुत्र वर्तते स सजुषोरुः इति सूत्रं विसर्गे भवति विसर्गे इत्युक्ते सूत्रसङ्ख्या अस्माकम् अपेक्षिता सजुषोरुः उपाद्याम् अस्ति महोदय अष्टमे अध्याये द्वितीये पादे एवं ससजुषोरुः इति सूत्रमस्ति इदानीम् आदेशप्रत्यययोः इति सूत्रम् अष्टमे अध्याये चतुर्थे पादे अस्ति आदेशप्रत्यययोः इति सूत्रम् अतः नाम पूर्वस्मिन् ऋत्वे कर्तव्ये परं षत्वम् असिद्धं भवति अतः षत्वस्य असिद्धत्वात् पिपठिष् इति वर्तते चेदपि ऋत्वदृष्ट्या षत्वं नास्ति इति कृत्वा तत्र सकारान्तं प्रातिपदिकम् अस्ति तत् पदमप्यस्ति इति कृत्वा इदानीं तस्य स्थाने नाम ऋत्वे ससजुषोरुः इति सूत्रेण सकारस्य स्थाने ऋत्वे पिपठिर् इति लब्धं पिपठिर् इति इदानीं प्रातिपदिकं लब्धं प्रातिपदिकं पदमपि इदानीं तत्र सूत्रम् उच्यते र्वो उपधायाः दीर्घ इकः इति सूत्रम् र्वोः उपधायाः दीर्घ इकः र्वोः अत्र र्वोः धातोः इति विशेष्यम् अध्याह्रियते तेन र्वोः धातोः नाम र्वोः धातोः इत्युक्ते रेफान्तस्य धातोः अथवा वकारान्तस्य धातोः उपधायाः इकः उपधाभूतस्य इकः रेफान्तस्य वा अथवा वकारान्तस्य वा उपधायाः इकः दीर्घः भवति कदा इत्युक्ते को संयोगाद्योरन्ते च इत्यस्मात् अन्ते च इत्यनुवर्तते एवं पदस्य इत्यधिक्रियते तेन पदान्ते इति लभ्यते एवञ्च पदान्ते यत्र रेफान्तधातुर्वा वकारान्तधातुर्वा वर्तते तस्य धातोः उपधायाः इकः दीर्घः भवति इति अस्य सूत्रस्य अर्थः इदानीं प्रकृते पिपठिर् इति प्रातिपदिकं तत् पदमप्यस्ति तत्र धातुः पिपठिर् इत्यपि धातुः यतः सन्नन्तस्य सनाद्यन्ताधातवः इति सूत्रेण धातुसंज्ञा अस्ति अतः पिपठिर् इति धातुसंज्ञकम् अस्ति पदमप्यस्ति तत्र अन्ते विद्यमानः रेफः अस्ति तस्य धातोः उपधायाः इकः पिपठिर् इत्यत्र ठकारोत्तरवर्तिनः इकारस्य दीर्घे सति पिपठीर् इति लभ्यते इदानीं रेफस्य खरवसानयोर् विसर्जनीयः इति सूत्रेण विसर्गे सति पिपठीः इति प्रथमेकवचने रूपम् पिपठीः अत्र एकमेव सूत्रमस्ति अन्यत् सर्वं समानं पिपठिष् इति प्रातिपदिकं सुप्रत्ययः
हल्ङ्यादिसूत्रेण लोपः पिपठिष् इति वर्तते। इदानीं ससजुषोरुः इति सूत्रेण ऋत्वे कर्तव्ये षत्वस्य आसीत्या ससजुषोरुः इति सूत्रेण ऋत्वे पिपठिर् इति जाते र्वोः उपधाया दीर्घ इकः इति सूत्रेण उपधायाः इकः दीर्घे पिपठीर् इति जाते सकारस्य रेफस्य विसर्गे पिपठीः इति रूपं सिद्ध्यति। तदेव अत्र मूले उच्यते ऋत्वं प्रति षत्वस्य असिद्धत्वात् ससजुषोरुः इति ऋत्वम्। तदनन्तरं र्वोः उपधायाः दीर्घ इकः रेफवान्तयोः धात्वोः उपधायाः इकः दीर्घः भवति पदान्ते पिपठीः इति प्रथमेकवचने रूपम्। अन्यत्र सर्वत्रापि अजादिषु प्रत्ययेषु केवलं प्रकृतिप्रत्यये संयोगः पिपठिषौ पिपठिषः पिपठिषं पिपठिषौ पिपठिषः इत्येवं रूपाणि। हलादिषु प्रत्ययेषु पुनः पदान्तत्वम् अस्ति इति कृत्वा पुनः दीर्घः प्रवर्तते पिपठीर्भ्यां पिपठीर्भिः पिपठिषे पिपठीर्भ्यां पिपठीर्भ्यः इत्येवं रूपाणि भवन्ति। एवमेव चिकीर्ष్ इति प्रातिपदिकम्। चिकीर्ष్ इति प्रातिपदिकम् अत्रापि पूर्वोक्त समानप्रत्यय अत्र समानप्रक्रिया चिकीर्षु सुप्रत्ययः तस्य लोपः चिकीर्षु इति वर्तते। पुनः ऋत्वं प्रति षत्वस्य असिद्धत्वात् ऋत्वं चिकीर् इति वर्तते। चिकीर् इति वर्तते। इदानीं रेफस्य विसर्गे चिकीः इति प्रथमेकवचने रूपम्। अजादिषु प्रत्ययेषु पुनः प्रवृत्तिप्रत्यये संयोगः चिकीर्षौ चिकीर्षः चिकीर्षं चिकीर्षौ चिकीर्षः चिकीर्ष అది వేరు అది కర్తుమిచ్చుః చికీర్షుః అని అది ఉప్రత్యయాంతమైన ప్రాతిపదిక అది ఉకారాంతంగా ఉంటుంది. ఇది వేరు ఇది హలంత ప్రాతిపదిక. ఇదం లేదని ఎవడు అనలేదు తల్లి. ఇది హలంత ప్రక్రియలో ఉన్నాం మనం. एवञ्च क्षम्यतां मम मात्रा भाषितमिति कृत्वा अहं तेलुगुभाषायामेव उक्तवान्। भवतीः अवगतमित्यहं चिन्तयामि। महोदय भवतः मातुः अपि व्याकरणे ज्ञानमस्ति वा? मम माता अपि संस्कृतं जानाति। अस्तु महोदय। नमो नमः माता। भवतः दर्शनेन वयं मोदाः स्मः अद्य। वयम् अग्रे गच्छामः। एवञ्च अत्र चिकीर्ष इति रेफान्तमिदं प्रातिपदिकम् अत्रापि पूर्वोक्ता प्रक्रिया। तदनन्तरं महोदय तत्र चिकीर्ष इत्यत्र रात्सस्य इति न भवति वा? हल्ङ्याभ्यो दीर्घात् इत्यस्मात् इति अनन्तरं शकारस्य रेफादेशः न भवति वा? अथवा शकारस्य लोपः भवति खलु रात्सस्य इत्यस्मात् इत्यनेन सूत्रेण? चिकीर् सु इत्यस्ति। इदानीं रात्सस्य इति सूत्रं कुत्र वर्तते? सुप्रत्ययलोपविधायकं सूत्रं कुत्र वर्तते? प्रथमं तु सुप्रत्ययस्य लोपः भवति। तदनन्तरं रात्सस्य खलु? इदानीं सकारसंयोगः भवेत् खलु। चिकीर् इति इदानीं चिकीर्षु इत्यस्ति। तत्र रात्सस्य इत्यनेन एवं भवद्भिः प्रथमेकवचने उच्यते खलु। आम् आं महोदय। एवम् एकं क्षणं। चिकीर्षु इति प्रातिपदिकं सुप्रत्ययः सुलोपः चिकीर्षु इति वर्तते। इदानीं चिकीर्षु इत्यवस्थायाम् एवं रात्सस्य इति सूत्रेण लोपः एवं चिकीर् इति रेफान्तम् इदं प्रातिपदिकं लब्धम्। इदानीम् अस्य विसर्गः चिकीः इति प्रथमेकवचने रूपम्। एवम् एवम् एकं
अस्तु अस्य नाम शकारान्तानां सप्तमी बहुवचने अत्र कश्चित् विशेषः अस्ति तदर्थं पुनः सूत्रम् आरभ्यते वयं तत् अग्रिमकक्षायां पश्यामः केवलं सर्वत्रापि सप्तमी बहुवचने रूपं किं भवति इत्येतदर्थम् अस्माभिः षष्ठी बहुवचनं यावत् तत्र विशेषः नास्ति इति कृत्वा सामान्यतया दृष्टम् अत्र शकारान्तानां सप्तमी बहुवचने विशेषः अस्ति वयं तद् अग्रिमकक्षायां पश्यामः प्रायः तस्यां कक्षायां वयम् इदं प्रकरणं समापयिष्यामः अवश्यं समापयिष्यते वयं विचारं कुर्मः तर्हि न समाप्येत अन्यथा एतत् समापयितुं शक्यते अग्रिमकक्षायां प्रायः इदं समाप्स्यते आं महोदय धन्यवादः धन्यवादः नमो नमः।